ध्यानम्। ॐ बन्धूककाञ्चननिभम् रुचिराक्षमालाम् पाशाङ्कुशौचवरदाम् निजबाहुदण्डैः बिभ्राणबिन्दुशकलाभरणम् त्रिनेत्रम् अर्धाम्बिकेशमनिशम् वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातम् भगवन् भवता मम देव्याश्चरितमाहात्म्यम् रक्तबीजवधाश्रितम् भूयश्चेच्छाम्यहम् श्रोतुम् रक्तबीजे निपातिते। चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच चकारकोपमतुलम् रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानम् महासैन्यम् विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोत मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटाः क्रुद्धा हन्तुम् देवीमुपाययुः आजगामहावीर्यः शुम्भो विश्वबलैर्वृतः निहन्तुम् चण्डिकाम् कोपात् कृत्वा युद्धम् तु मातृभिः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रम् मेघयोरिव वर्षतोः चिच्छेदास्ताञ्छरांस्ताभ्याम् चण्डिका स्वशरोत्तरैः ताडयामास चाङ्गेषु शस्त्रोघैरसुरेश्वरौ निशुम्भो निशितम् खड्गम् चर्म चादाय सुप्रभम् अताडयन्मूर्ध्निसिंहम् देव्या वाहनमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशु चिच्छेदचर्म चाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिम् चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखा गताम् कोपाध्मातो निशुम्भोत शूलम् जग्राहदानवः आयातम् मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्याथ गताम् सोऽपि चिक्षेपचण्डिकाम् प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तम् तमायान्तम् दैत्यपुङ्गवम् आहत्य देवी बाणोघैरपातयत भूतले तस्मिन् निपतिते भूमो निशुम्भे भीमविक्रमे भ्रातर्यतीव सङ्क्रुद्धः प्रययौ हन्तुमम्बिकाम् सररस्तस्तथात्युच्चैर्गृहीत परमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषम् बभौ नभः तमायान्तम् समालोक्य देवी शङ्खमवादयत् ज्याशब्दम् चापि धनुषश्चकारातीव दुःसहम् पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानाम् तेजोवधविधायिना ततः सिंहो महानादैस्त्यादितेभ महामदैः पूरयामास गगनम् गाम् तथैव दिशो दश ततः कालीम् समुत्पत्य गगनम् क्ष्मामताडयत् कराभ्याम् तन्निदानेन प्राक्खणास्ते तिरोहिताः अट्टाट्टहासमशिवम् शिवदूती चकारः तैः शब्दैरसुराश्रेषु शुम्भः कोपम् परम् ययौ दुरात्मम् तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभिहितम् देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्तीवन्निकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तम् लोकत्रयान्तरम् निर्घातनिस्वरो घोरो जितवानवनीपते शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रहिताञ्छरान् चिच्छेदस्वशरैरुग्रैः शतशोधसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतम् सतताभिहतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघानशरैर्देवीम् कालीम् केसरिणम् तथा पुनश्च कृत्वा बाहूनामयुतम् दनुजेश्वरः चक्रायुधेन दिलिजश्छादयामास चण्डिकाम्
ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि स्वशरैः सायकांश्च तान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वै हन्तुम् दैत्यसेना समावृतः तस्यापतत एवाशु गदाम् चिच्छेदचण्डिका खड्गेन शितधारेण सतशूलम् समाददे शूलहस्तम् समायान्तम् निशुम्भममरार्दनम् हृदि विव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निःसृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवर्ततः शिरश्चिच्छेदखड्गेन ततोऽसावपतद्भुवि ततः सिंहश्च खादोग्रम् दंष्ट्राक्षुण्णशिरोधरान् असुरांस्तांस्तथा काली शिवदूती तथा परान् कौमारी शक्तिनिर्भिन्नाः केचिन्नेषुर्महासुराः ब्रह्माणी मन्त्रभूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाः पेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डम् खण्डम् च चक्रेण वैष्णव्यादानवाः कृताः वज्रेण चैन्द्रीहस्ताग्रविमुक्तेन तथा परे केचिद्विनेषुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः ओम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये निशुम्भवधो नाम 9मोऽध्यायः।